असौ नासावंश तुहिनगिरिवंश ध्वजपडी त्वदीयो नेतीय फलदुफलमस्माकमुचितं वहत्यन्तर्मुक्ता शिशिरकरनिःश्वास कलितं समृद्ध्या यथासां बहिरभिषमुक्ता मणितर प्रकृत्या रक्तायास्तव सुदतिदन्त चतरुचे प्रवक्ष्ये सादृश्यं जनयदुपलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागतरुणीतं तुलामध्यारोढुं कदमिव विलञ्चेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रैस्य पिबतां चकोराणामासीत् अधिरसदया सञ्जुजडिमा अधस्ते मिहितांशो अमृतलहरीं माम्लरुचय बिबन्ति स्वच्छन्तं निशि निशि काञ्चिगदिया अविश्रान्तं भक्त्युर्गुणगणगदाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासिनया स्फटिकतृषतश्चर्च विमयी सरस्वत्या मूर्तिः परिणमधिमाणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डां च त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशद कर्पूर शकला विलीयन्ते मादस् तव वदन ताम्बूल कपला विभञ्ज्या गायन्ति विविधमपधानं पशुपतेः त्वया रप्ते वक्तुं चलितशिरसा साधुवचनी ददीयैर्माधुर्यैरपलपिततन्त्री कलरवां निजां वीणां वाणी निचुलयदि चोलेन निपृतं कराग्रेण स्पृष्टं दुहिनगिरिवत्सलदया गिरीशेनो उदस्तं मुहुरतरपानाकुलतया कराग्राह्यं शम्भोर्मुखमुहुरवृन्दं गिरिशुते कदङ्गारं ब्रूमस्तव सुभुगमौपं यरहितं भुजाश्लेषान्नित्यं पुरतमयितु कण्डकवती तव ग्रीवा दत्ते मुखकमलनालश्रियमियं स्वतश्वेताकालागरु बहुलजम्बालमलिना मृणालीलालित्यं वहति यदतो हारलतिका गले रेकास्तिस्रो कदिगमहगीतैकनिपुणे विवाहव्यानत्त प्रगुणगुणसङ्ख्या प्रतिभुव विराजन्ते नानाविध मधुररागाकरभुवा त्रियाणां क्रमाणां स्थितनियमसीमा नैव ते मृणाली मृद्वीनां तव भुज। तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनै नहेभ्यः सन्त्रस्य प्रथममदनात् अन्धगरिबो चतुर्णां शिशानां समम् अभयहस्तार्पणधिया।